वधव्यो जानेति एकधा ब्रह्मण उपहरति एकधैव यजमान आयुः तेजो दधाति सुयकान्ताय कल्याणधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपदैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः आदित्यवर्णं तमदस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भिवदनियदास्ते आवाहितेभ्य सर्वेभ्य देवताभ्यो नमः मन्त्रपुष्पाणि समर्पयामि आत्मप्रदक्षिण नमस्कारान् समर्पयामि
स्थान पश्यो नवंत शिवेन चक्षुषा पश्यताप शिवया तनुवोपस्पृश तत्वच मे सर्वागो अग्ने गौरप्सुषदो हवे वो मयि वर्चो बलमोजो निधत्ता पवमानस्सु वर्चनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देव जनाः पुनन्तु मनवो धिया ओम आप्याय स्वसमेतु ते विश्वदः सोमवृष्णयो भवावाजस्य संगधे ओम क्षीरेण स्नपयामि ओम दधिक्रवन्न अकारिषञ्जष्णारस्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयुगुंषितारिषतो दध्ना स्नपयामि शुक्रमसिज्योतिरसि तेजोऽसि देवो वस्सवितोत्पनात्मक्षेत्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्ञेन स्नपयामि मधुवातारतायते मधुक्षरन्ति सन्धवः माध्वीर्न सन्तोषधीः मधुनक्तमुतोषसि मधुमत्वार्थिवगोरजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माध्वेर्गवो भवन्तु नः मधुना स्नपयामि स्वादुः पवस्पदिव्याय जन्मने स्वादुरिन्द्राय सुहवेतु नाम्ने अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुजस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तौ आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमूर्त इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः स्वस्तिर्मानुषेभ्यः ॐ शान्ति शान्ति शान्तिः ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयङ्गामश्वम् पुरुषाणः चन्द्राम् प्रभासाम् यजसा ज्वलन्तीम् श्रियम् लोके देवजष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्वेणश्यताम् त्वाम् नृणे आदित्यवर्णे तपसो धियातो वनस्पतिस्तव वृक्षोऽथ बिल्वः अस्य मयि शेषयदायः कर्तमेन प्रजापोदामयि सम्भव कर्तमा त्वम् माम् भजस्वत्माक्षेयेन सौख्यम् लभाम्यः चन्द्रभालक्ष्मीमेषाणाम् सूर्याभाम् त्रयमेश्वरीम् चन्द्रसूर्याय सर्वाभाम् श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनवायुर्धनम् सौर्यधनम् वसुः धनमिन्द्र बृहस्पतिर्वरुणम् धनमश्नुते वैनतेय सोमम् पिब सोमम् पिबतु वृत्रः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिनि न क्रोधो न जमात्सर्यम् न लोभो न शुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् जपेत् सदा वर्षन्धुदेवेभावरदेवोऽप्रत्य विद्युतः ओहम् च सर्वबीजान्यव ब्रह्मद्विषु ओजहि पद्मप्रिये पद्मे पद्महस्ते पद्मालये पद्मदलाय दाक्षे लक्ष्मी दिव्यैर्गजेन्द्रियैर्मणिगणखचरे स्नापिदाहे मगुम्भवेः नित्यम् सा पद्महस्ता भवतु गृहे सर्वमाङ्गल्ययुक्ता
लक्ष्मीं क्षीर समुद्र राजतनयां श्रीरंग धामेश्वरीं श्रीमन्मन्दगडाक्षलब्ध विभव ब्रह्मेन्द्र गङ्गाधरा त्वां त्रैलोक्यगुणं विनीं सरसिजां वन्दे मुकुन्द प्रिया शुद्ध लक्ष्मीर्वाक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मी च प्रसन्ना मम सर्वदा वराङ्कुशोपाचमभेतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीन्द्रां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते महादेव्यै च विद्महे विष्णुभक्ते च धीमहि तन्नो लक्ष्मीं प्रचोदयात्। ॐ यस्ते मन्यो विधद्वज्रदायकसः ओजः पश्यति विश्वमानुषको साक्यामदा समार्यन्त्वया युजा सहस्कृतेन सहसा सहस्वता मन्यं विषयेलते मानुषेर्या पाहि नो मन्यो तपसा सजोषाः अभे मन्यो तपसस्तवे तपसा युजा विजहि शत्रोणो अमित्रः वृत्रः दस्यः च विश्वावसोऽन्यापरात्मन्नः त्वं हि मन्यो अभिभूत्योजा स्वयम्भोर्भाम अभिमातिशाः विश्वचर्षणिस्सहृत्सः आवानस्मात्पोजपृतनासुधेहि अभागः सन्न पपरे स्मितवक्रत्वात् विदश्च प्रचेतः तन्त्वा मन्यो कदर्च हीलाहं स्वातनोर्बलदेया यमेः भूमिर्भोम्नाद्योर्वरिणान्तरिक्षम् महित्वा उपस्थे दे देव्यदिदे किमन्नादमन्नाध्यायादधे आयङ्गोः प्रश्निरक्रमे दशनन्मातरम् पुनः पितरम् च प्रयञ्छुवः त्रिगुंशद्धाम विराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहत्युभिः अस्य प्राणादपानत्यन्तश्चरतिरोचना व्यख्यन्महिदस्वः यत्वा क्रुद्धः परो वपमन्युना यदवर्त्या महेन्देवीम् विष्णुपत्नीम चूर्याम् प्रतीचीमेनागुम् हविषाय यामः त्रेधा विष्णुरुगाय विचक्रमे
महेन्द्रिवम् पृथिवीमन्तरिक्षम् तच्छ्रोणैर्दिष्टव इच्छमाना पुण्यगुष्णोकम् यजमानाय कृण्वति योना पृथिवी भवान् रक्षरा निवेशने यच्छानः शर्म सप्रधाः अदितिर्देवा गन्धर्वा मनुष्या पितरोऽसुरास्तेषागुम् सर्वभूतानाम् माता मेदिनी महता महेशा वित्री गायत्री जगत्युर्वे पृथ्वी बहुल विश्वभूतागतमागाय सत्येत्यमृतेति वस्तिष्ठः इक्षुचालियवसस्य फलाढ्यैः पारिजाततरुशोभितमूले स्वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधरित्रीम् श्यामाम् विचित्राम् नवरत्नभूषिताम् चतुर्भुजाम् तुङ्गभयोधरान्विताम् ॐ नीलाम् देवी गोशरणमहम् प्रपद्ये स्तोमत्रयस्त्रिवंशे भुवनस्य पत्नीव स्वद्वादे अभिनो गृणाहि भृतपते सविताधिपत्यै पयस्पतिरन्तिराशाणोऽस्तु ध्रुवादिजाम् विष्णुपत्यघोरास्येजाना सहसो या मनोता बृहस्पतिर्मातरिश्वोत वायुः सन्धु वामावात अभिनो गृणन्तु विष्टम्भो दिवो धरण पृथिव्या अस्येजाना जगतो विष्णुपत्नी विश्वव्यजायन्ते गुभूति शिवानो अस्त्वदितिरुपस्थे मृगो न भेमः कचरो गरिष्ठाः यस्योरिशत्रशो विक्रमणेषु अधिक्षयन्ते भवनानि विश्वा गन्धत्वारान् दुराधर्षान् नित्यपुष्टाम् करीषिणे ईश्वरीगुम् सर्वभूतानाम् च विहो बह्वये श्रियो अपाम् पुष्पम् आयतनवान् भवति अग्निर्वा अपामायतनो आयतनवान् भवति यो अग्नेरायतनम् वेद आयतनवान् भवति आपो वा अग्नेरायतनो आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनम् वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति योमुष्यतपद आयतनम् वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनम् वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनम् वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति।